ॐ नमो नारायणाय। ॐ नमो नारायणाय। ॐ नमो नारायणाय। पृकभृगुमुनिमोहिन्यम्बरीशादिवृत्तेषु अयितव हि महत्त्वं सर्वशर्वादिजैत्रम् स्थितमिह परमात्मन्निष्कलार्वाकभिन्नं किमपि यतव भातं तद्धि रूपं तवैव मूर्तित्रयेश्वर सदाशिवपञ्चकं यत् प्राहुः परात्मवपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे तत्रापि सात्विकतनुं तव विष्णुमाहुः धाता तु सत्त्वविरलो रजसैव पूर्णः सत्त्वोत्कटत्वमपि चास्ति तमो विकारच्चेष्टादिकं च तव शङ्कर नाम्नि मूर्तौ तं च त्रिमूर्त्यधिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः शंसन्त्युपासनविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहु न प्रमाणम् श्रीशङ्करोऽपि भगवान् सकलेषु तावत् त्वामेव मानयति यो न हि पक्षपाति त्वन्निष्टमेव स हि नाम सहस्रकादि व्याख्याद्भवत्स्तुतिपरश्च गतिं गतोऽन्ते मूर्तित्रयातिगमुवाच च मन्त्रशास्त्रस्यादौ कलाय सुषमं सकलेश्वरं त्वां ध्यानं च निष्कलमसौ प्रणवे खलु उक्त्वा त्वामेव तत्र सकलं निजगादनान्यम् समस्तसारे च पुराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक् सत्यपदत्रिभागतः परं पदं ते कथितं न शूलिनः यद्ब्राह्मकल्प इह भागवतद्वितीयस्कन्धोदितं वपुरनावृतमीशधात्रे तस्यैव नाम हरिशर्वमुखं जगाद श्रीमाधवः शिवपरोऽपि पुराणसारे ये स्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या व्यासो हि तेन कृतवान् अधिकारी हेतोः स्कान्दादिकेषु तव हानिवचोऽर्थवादैः भूतार्थकीर्तिरनुवादविरुद्धवादौ त्रेधार्थवादगतयः खलु रोचनार्थाः स्कान्दादिकेषु बहवोऽत्र विरुद्धवादाः त्वत्तामसत्त्वपरिभूत्युपशिक्षणाद्याः यत्किञ्चिदप्यविदुषापि विभो मयोक्तं तन्मन्त्रशास्त्रवचनाद्यभिदृष्टमेव व्यासोक्तिसारमय भागवतोपगीत क्लेशान् विधूय कुरु भक्तिभरं परात्मन् श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।